आवह ताम आवगजातवेदो लक्ष्मीमनवकामिनी यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणगम् अश्वपूर्वां रथमध्याम् अस्तिनाद प्रबोधिनीं श्रियं देवीमुभव्ये श्रीमादेवी दुषदां कां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां चलन्तीं तृप्तां दर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रवसां शशाजलन्तीं श्रियं लोके देवदुष्टामुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तव ज्योतिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्ति आयाच्च भाग्य अलक्ष्मी उपैतु मां देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृत्तिं ददातु मे शुद्धिभासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यगम् अबूलिमसंवृत्तिं च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां गरिषिणीं ईश्वरीं सर्वभूतानां त्वामिहोपह्वये श्रियं मनसगगाममागूतिं वासः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीशयदां यशः कर्तमेना प्रजाभूता मयि सम्भव कर्तमां श्रियं वासय मे कुले मातरं पद्ममालिनी आपस्सुजन्ति चिक्लानि चिक्लीतवसमे गृहे निसदेवीं मातरं श्रियं वासय मे कुले आर्द्रां यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां पुष्करणीं पुष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह ताम आवगजातवेदो लक्ष्मीमनवकामिनीं यस्यां हिरण्यं गावो दास्यो स्वानिन्देयं पुरुषानगम् यस्सुसि प्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियणपञ्चदशसञ्च श्रीकामः सततं चरेत् पद्मासने पद्मोरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अस्त्रयस्वाजाविगोरदं प्रजानां भवसि माता आयुष्मन्दं करोतु मां धनमग्नि धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिस्वर्णे धनमस्तु ते वैनदेय सोमं पिबतु वृत्तः सोमं धनस्य सोमिनो मह्यं ददाति सोमिनिः न क्रोधो न समाचर्यं न लोभो नासुभामधि भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु ये विभावरिदो अप्रयस्य विद्युतः रोगन्तु सर्वबीजा नयो ब्रह्म दिशो जगी पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये मनोनुकूले त्वत्पादपद्मं मयि सन्निधत्त्वगा यासां पद्मसनस्तविपुलकडितडी पद्मपत्रायताक्षी गम्भीरावृत्तनाभिसलवरणविधां सुप्रवस्त्रोत्रियां लक्ष्मीं दिव्यै गजेन्द्रै मणिगणखचितैः स्थापिता हेमकुम्भै नित्यं च पद्महस्ता मम वसुगृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं। दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवा ब्रह्मेन्द्रा गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। पराङ्कुशौ वासमयी मुद्रां करैर्लदन्तीं कमलासनस्तां पालार्ककोटिप्रतिमां त्रिनेत्रां भजेमं जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थिकसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। नारायणि नमोऽस्तुते। नारायणि नमोऽस्तुते। विष्णुपत्नी च मादेवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मीश्च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि।